द्वारिकाधीश की जय। अथैतदप्यशक्तोषि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागन् ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानाभ्यासात् ज्ञानाद् ज्ञानौ विशिष्यते। ध्यानात् कर्मफलत्यागात् चानीन्तनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च। निर्ममो निरहङ्कारः समदुःखसुखक्षमी। सन्तुष्टः सततयोगी यतात्मा दृढनिश्चयः। मय्यर्पितं मनोर्बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्न द्विजते लोको लोकान्न द्विजते च यः। हर्षामर्षभयोद्वेगैर्मुक्तो यः न स च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथ। सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति। शुभाशुभपरित्यागी